सर्वे इदं आन् कृत्वा स्थापयन्ति चेत् मम सौकर्यं भवति वीडियो। ओम श्री गुरुभ्यो नमः। हरि ओम। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। विधाय हृदि विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः। अखिलागम संचारि श्रीकृष्णाख्यं ब्रह्म ध्यात्वा गोवर्धनसुखी स्तनुते न्यायबोधिनीम्। एतावत्पर्यन्तं तेजसः निरूपणपर्यन्तं ग्रन्थः समाप्तः। तदुत्तरमस्ति वायुः। किमिति एवं पृथिव्यादित्रकं निरूप्य वायुं निरूपयति रूपरहितेति। रूपरहितस्पर्शवान् वायुः सः ग्रन्थः। शौरि भवती एकवारं पठतु। सः ग्रन्थः वायुग्रन्थः। शक्नोति वा? नैव शक्यते। तर्हि भवतु अन्यः कश्चित् पठतु। चिन्मय वायुग्रन्थं पठ। रूपरहितः स्पर्शवान् वायुः सद्विविधः नित्यो नित्यश्च नित्यः परमाणुरूपः अनित्यः कार्यरूपः पुनस्त्रिविधः शरीरेन्द्रियविषयभेदात् शरीरं वायुलोके इन्द्रियं स्पर्शग्राहकं त्वक् सर्वशरीरवर्ती विषयो वृक्षादिकम्पनहेतुः शरीरान्तसञ्चरी वायुः प्राणः स च इकोप्युपाधिभेदात् प्राणापानादिसंज्ञां लभते। अत्र किमस्ति? रूपरहितस्पर्शवान् वायुः इति अस्ति। इदमेकम् एव पदं। रूपरहितस्पर्शवान् इति एकमेव पदं। तस्य समासः कथं भवेत् इति केनचित् वक्तुं शक्यते वा? कयाचित् वा? सुब्रह्मण्य भवान् मा वदतु, अन्ये वदन्तु। रूपेण रहितः रूपरहितः। इतोपि स्पर्शः अस्य अस्ति इति स्पर्शवान्। रूपरहितश्च स्पर्शवान् च रूपरहितस्पर्शवान् सः वायुः। रूपरहितश्चासौ स्पर्शवांश्च रूपरहितस्पर्शवान् इति कर्मधारय। भवतु तथैव। मम अभ्यासः एवमस्ति कर्मधारयस्य। असौ इति मध्ये उच्यते। तदानीम् अभेदः सम्यक् प्रतिभाति। तर्हि किमस्ति अत्र? रूपरहित इति एकं पदमस्ति, स्पर्शवत् इति अपरं पदमस्ति। रूपरहितः कश्चिदस्ति, स्पर्शवान् च अस्ति। इदं द्वयमपि यत्र एकत्रैव भवति सः भवति वायुरित्यर्थः। एवं खलु? यः रूपरहितः स्पर्शवान् उभयमपि भवति। तर्हि अत्र किं जातम्? अस्माकं भागद्वयं दत्तं, विशेषणद्वयमिति इदमेव उच्यते। तर्हि वायोः वर्णनार्थं किं किम् इदानीं वायुः विशेष्यमिति चिन्तयतु। इदानीम् एवमेव खलु? रूपरहितस्पर्शवान् वायुः इत्यत्र वायुः विशेषणम् इदम् अन्यच्च सर्वं क्षम्यतां, वायुः विशेष्यम् अन्यत् सर्वं विशेषणं भवति। तर्हि तत्रापि पुनः विशिष्टम् एकं विशेषणम् इत्यर्थः। रूपरहितस्पर्शवान् इत्यत्र विशिष्टम् एकं नाम विशेषण विशिष्टम् अन्यत् किञ्चित् विशिष्टं नाम रूपरहित इति स्पर्शवान् इत्यस्य एवमेव खलु? रूपरहितश्चासौ स्पर्शवांश्च इति उच्यते चेत् अस्य कः अर्थः? स्पर्शवान् यः अस्ति सः रूपरहिता अभिन्नः इत्यर्थः। नीलमुत्पलम् इत्यत्र नीलञ्च तदुत्पलञ्च नीलोत्पलम् इत्यत्र कः आशयः? नीलरूपविशिष्टा अपेक्षया अभिन्नं यत् उत्पलम् इत्यर्थः। तर्हि उत्पलं किं जातं? नीलरूपविशिष्टाभिन्नं सञ्जातम् अथवा नीलरूपविशिष्टम् इत्यर्थः भवति। तर्हि तद्वदेव प्रकृतेपि अत्र किञ्चित् विशिष्टमस्ति। किं विशिष्टं तत्? विशिष्टं किं तत्? रूपरहितत्वविशिष्टस्पर्शवत्वम् इति इदं विशिष्टं यदस्ति तत् वायोः विशेषणम् इति उच्यते। रूपरहितत्वविशिष्टस्पर्शवत्वम्। अयमर्थः कथं लभ्यते इति चेत् इदानीं विग्रहवाक्यम् उच्यते खलु, तेनैव अयम् अर्थः लभ्यते। अस्य विवरणं कथं क्रियते? रूपरहितस्पर्शवान् इति अस्य विवरणं कथं क्रियते इत्युक्तौ रूपरहितत्वे सति
स्पर्शवत्वं वायोर्लक्षणं तथा च कथमुच्यते रूपरहितत्वे सति स्पर्शवत्वम् इदानीं सतिसप्तम्याः प्रयोगः कुत्र भवति इति ज्ञायते खलु कस्मिन् अर्थे वा भवति इति ज्ञायते खलु ज्ञायते वा आम् सर्वैः वक्तव्यम् इदानीं केनचित् उच्यते मया ज्ञायते इति कृत्वा अग्रे गम्यते चेत् क्लेशः किं महोदय सतिसप्तम्याः प्रयोगः कुत्र भवति कस्मिन् अर्थे च भवति इति ज्ञायते वा आम् कुत्र भवति एका क्रिया यदा भवति साक्षात् यदा तदेव अपरा क्रिया भवति तदा इतोपि किञ्चित् किमपि नास्ति सतिसप्तम्याः प्रयोगस्थले अर्थवर्णनवेलायां कथमुच्यते इति यदा एका क्रिया भवति तदा अपरा न क्रिया न वर्तते तस्मात् सतिसप्तम्याः प्रयोगस्थले कः अर्थः कस्यां विभक्तौ भवति कस्यां विभक्तौ अर्थः भवति रामे सप्तम्यां गच्छति भवति। सति रामे गच्छति सति इति मया उक्तं रामे गच्छति सति एवं सतिसप्तम्याः प्रयोगः भवति अस्य अर्थः कः रामे किञ्चित् अस्ति इति आशयः वा साधारणतया सप्तमी यत्र भवति भूतले घटः अस्ति इत्युक्तौ सप्तमी यस्मात् नाम यस्य पद नाम प्रातिपदिकस्य उत्तरं सप्तमी विभक्तिर्भवति सः प्रातिपदिकार्थः अधिकरणं भवेत् अधिकरणार्थे खलु सप्तमी विभक्तिः अतः भूतलम् अधिकरणम् इति भवति तद्वदस्ति वा रामे गच्छति सति इत्यत्र नास्ति भावलक्षणं वर्तते भावलक्षणम् इत्यस्य कः आशयः प्रथमा एव नाम तत्र अतिरिक्तः न अतिरिक्तः अर्थः नैव उच्यते सप्तम्याः साधारणतया यः अर्थः उच्यते सः अर्थः प्रकृत्या नैव स्वीक्रियते भावः नाम सेवकः भावार्थे इत्युच्यते अथवा भावार्थे कर्मणि प्रत्ययः भवति इत्युच्यते भावार्थे कर्मणि प्रत्ययः इत्यस्य कः आशयः तत्र अर्थः विशिष्य तत्र किमपि कर्मण्यार्थः न भवति इत्याशयः तद्वत् सतिसप्तमी स्थले अपि सप्तम्याः न कोऽप्यर्थः भवति तर्हि प्रथमा विभक्त्यन्तस्थले यादृश अर्थवर्णनं क्रियते तादृश अर्थवर्णनम् अत्र क्रियते इदं सर्वम् अहं साधारणरूपेण वक्ष्यामि व्याकरणपरिभाषादिकं किमपि अत्र नैव योजयामि अतः एवञ्च किं भवति रामे गच्छति सति इत्यस्य कः आशयः रामः यदा गच्छति इत्यर्थः रामः यदा गच्छति तदा किञ्चित् अभूत् रामे गच्छति सति शुनकः आगतः रामः यदा गच्छति तदानीं शुनकः आगतः इत्यर्थवर्णनं तस्य तर्हि तत्र सप्तमी विभक्तिरस्ति चेत् तर्हि तस्य प्रथमा विभक्त्यन्ते अन्तप्रयोगे प्रथमा विभक्त्यन्तप्रयोगे यादृशार्थः तादृशेव अर्थः भवति इदमेव मया वक्तव्यमासीत् भवतु तत् साधारणतया किन्तु यत्र लक्षणादिवाक्येषु एवं रीत्या यत्र लक्षणादिवाक्येषु सतिसप्तमी प्रयुज्यते तदा सतिसप्तमी यत्र प्रयुज्यते तत्र वैशिष्ट्यम् अर्थः सम्बन्धः भवति अर्थः वैशिष्ट्यं नाम किं सम्बन्धः इदानीं पश्यन्तु कथमस्ति रूपरहितत्वे सति स्पर्शवत्वम् इत्यस्ति रूपरहितत्वे सति स्पर्शवत्वम् इदानीं रूपरहितः इत्यस्य रूपरहितत्वम् इत्यस्य भेदः अस्ति वा रूपरहितत्वम् इति धर्मः इतोपि सत्यं एकः धर्मः अपरः धर्मी भवतु रूपरहितशब्दस्य कः अर्थः रूपं नास्ति रूपेण विना इति क्लेशः तत्र कश्चन भेदः अस्ति सुब्रह्मण्य भवान् किमपि वक्तुं शक्नोति वा अत्र रूपाभावः इति कस्य अर्थः रूपस्य अभावः तथा नास्ति प्रकृते कस्य पदस्य रूपाभावः इत्यर्थः इति
प्रश्नः किमपि नास्ति, मया अत्र पृष्टं रूपरहितशब्दस्य रूपरहितत्वशब्दस्य च कः अर्थभेदः, भेदः अस्ति वा न वा, द्वयमपि एकमेव वा इति। रूपं नास्ति इत्येव अर्थः लभ्यते। सत्यं सत्यं, भवतु, एवं भवतु। भूतले घटो नास्ति इत्यस्य घटाभाववत् भूतलम् इत्यस्य च भेदः अस्ति वा? घटो नास्ति घटाभाववत् भूतलम् नास्ति। भेदः नास्ति वा? घटाभाववत् भूतलम् इति तु भूतलस्य वर्णनमस्ति विशेष। तर्हि घटाभाववत् इत्यनेन अभावविशिष्टम् इत्यर्थः। अवगतम्? अभावविशिष्टम् इत्यस्य अभावविशिष्टात् अभावः भिद्यते वा न वा? अभावविशिष्टात् अभावो विद्यते, तदेव प्रकृते अपि। रूपरहितः नाम रूप अभावविशिष्टः भवति। रूपरहितत्वं नाम रहितत्वम् इति यदा प्रयुज्यते त्वप्रत्ययान्तस्य अभावः। अवगतः? रहितशब्दस्य अभावविशिष्टः तस्यैव रहितशब्दस्य यदि त्वप्रत्ययो भवति तर्हि तत्र अभावः अर्थः। धर्मः इत्युक्तं खलु, रूपरहितत्वं नाम किं? रूपरहिते विद्यमानः धर्मः। तर्हि रूपरहितः कः? अभावविशिष्टः। अभावविशिष्टे विद्यमानः धर्मः कः? अभावः। घटत्वविशिष्टे घटे विद्यमानः धर्मः कः? घटत्वम्। अभावविशिष्टे विद्यमानः धर्मः अभावत्वम्। अतः रूपरहितत्वम् इत्यस्य रूपाभावः इत्यर्थः। चिन्मया, भवतां गृहस्य पार्श्वे किं कन्स्ट्रक्षन् वर्क् किमपि चलति वा? आं महोदय। यत् सम्यक् श्रूयते। तर्हि इदानीं किं जातं? रूपरहितत्वं नाम किं? रूपाभावः इत्यर्थः। रूपरहितत्वं नाम रूपाभावः इति। इदानीं किमुक्तं? लक्षणस्थले यत्र सतिसप्तम्याः प्रयोगः क्रियते तत्र सामानादेन वैशिष्ट्यम् अर्थः इत्याशयः। वैशिष्ट्यं नाम सम्बन्धः इति। तथा च रूपरहितत्वे सति स्पर्शवत्वं वायोर्लक्षणम् सत्सप्तम्याः विशिष्टार्थकतया इत्युक्तं भवतु। इदानीं सामानाधिकरण्यं नाम किम् इति स्मर्यते वा? तर्कप्रवेशे उक्तम्। तन्निष्ठ आदेयता निरूपित अधिकरणतावन्निष्ठ अधिकरणता निरूपित आदेयता। सम्यक्। चिन्मया स्मर्यते वा? तन्निष्ठ अधिकरणता निरूपित आधेयता। तन्निष्ठ आधेयता निरूपित। तन्निष्ठ आधेयता निरूपित अधिकरणता वन्निष्ठ। अधिकरणता वन्निष्ठ निरूपकः आधेयता। अधिकरणता वन्निष्ठ अधिकरणता निरूपित आधेयता। सर्वं सम्यक् पठनीयम्। अत एव तत्सर्वं विशिष्य अन्यथा पश्यतु। इदानीं यदि तत्र मया पृथक् तद् नैव पठितं स्यात्, तत्सर्वम् इदानीं मया अत्र सामानाधिकरण्यमिति प्रथमवारम् आगच्छति तत्र पाठनीयं भवति। भवतु। इदानीम् इदं नाम किं? सामानाधिकरण्यं। सामानाधिकरण्यं नाम किम् इत्युक्तं? समानम् अधिकरणं ययोः भवति तौ द्वौ समानाधिकरणौ तयोर्भावः सामानाधिकरण्यं। तयोः विद्यमानः धर्मः भवति सामानाधिकरण्यम् इत्युक्तं पूर्वं। तर्हि अत्र प्रकृते अपि सामानाधिकरण्यम् उच्यते। कयोः सामानाधिकरण्यम् उच्यते? रूपरहितत्वम् एवं स्पर्शवत्वम् इत्यनयोः सामानाधिकरण्यम् उच्यते। रूपरहितत्वम् इति इदं कुत्र अस्ति? रूपरहितत्वं नाम किम् इत्युक्तं? रूपरहितत्वं नाम रूपाभावः। रूपरहितत्वं नाम रूपाभावः।
तत् कुत्र अस्ति इत्युक्तौ तत् वायौ अस्ति। वायौ एव स्पर्शवत्वमप्यस्ति। तर्हि रूपरहितत्वं नाम रूपाभावस्य एवं स्पर्शवत्वस्य च समानम् अधिकरणं किं प्रकृते वायु। अतः अनयोः मध्ये किमस्ति समानाधिकरण्यम् अस्ति। अतः किं भवति सामानाधिकरण्यसम्बन्धेन रूपरहितत्व विशिष्टं किं भवति स्पर्शवत्वं भवति। किं भवति सामानाधिकरण्यसम्बन्धेन रूपरहितत्व विशिष्टं स्पर्शवत्वं भवति। अवगतम्? इदमेव रूपरहितस्पर्शवान् इत्यनेन उच्यते। तथा च कथं वक्तव्यं रूपरहितत्वनिष्ठ आधेयता निरूपित अधिकरणतावत् वायुनिष्ठ अधिकरणता निरूपित आधेयताश्रयः स्पर्शवत्वम् इति तत्र अर्थः लभ्यते। सतिसप्तम्याः विशिष्टार्थकतया सामानाधिकरण्यसम्बन्धेन रूपत्वावच्छिन्न प्रतियोगिता का भाव विशिष्ट स्पर्शवत्वं लक्षणं लक्षणमिति फलितार्थः इत्युच्यते। भवतु इदानीम् अस्माभिः रूपरहितत्व प्रभृति गतं। रूपरहितत्वं नाम किमित्युक्तं रूपाभावः इति खलु उच्यते। रूपाभावः इदानीम् अभावप्रतियोगिनोः कथं भवति इत्यपि तत्र तर्कप्रवेशे उक्तं। किं रूपाभावः इत्यस्य कः आशयः रूपं नास्ति इति प्रतीत्या यः उच्यते सः भवति रूपाभावः। तस्य प्रतियोगी किं रूपं। तर्हि रूपनिष्ठ प्रतियोगिता निरूपकः अथवा रूपनिष्ठ प्रतियोगिता निरूपित अनियोगिताश्रयः अभावः इत्यर्थो लभ्यते। इदमेकमस्ति। तदुत्तरं तत्रैव आदौ किमपि उक्तं किमिति रूपं प्रतियोगी चेत् प्रतियोगिता रूपनिष्ठा प्रतियोगितावच्छेदकं रूपत्वं रूपत्वावच्छिन्ना प्रतियोगिता इति इदमपि पठितं। तर्हि इदानीम् इदं सर्वम् एकवारं एकत्रीकृत्य पश्यामश्चेत् कथं भवति। रूपरहितत्वम् इस् इक्वल् टु रूपाभावः तत् इस् इक्वल् टु रूपनिष्ठ प्रतियोगिता निरूपित अनियोगिताश्रयः तत् इस् इक्वल् टु रूपत्वावच्छिन्न प्रतियोगिता निरूपित अनियोगिताश्रयः अथवा रूपत्वावच्छिन्न प्रतियोगिता निरूपकः अभावः। अवगतम्? तथा च इदानीं रूपरहितत्वमित्यस्य अत एव रूपत्वावच्छिन्न प्रतियोगिता निरूपक अभावः इत्यर्थो लभ्यते। तत् वैशिष्ट्यं तस्य तत् केन सम्बन्धेन विशेषणं भवति स्पर्शवत्वे इत्युक्तौ सामानाधिकरण्यसम्बन्धेन। अतः सामानाधिकरण्यसम्बन्धेन रूपत्वावच्छिन्न प्रतियोगिता निरूपकाभाव विशिष्ट स्पर्शवत्वम् इति वायोर्लक्षणम् इति फलितः अर्थः लभ्यते इति उच्यते। रूपत्वावच्छिन्न प्रतियोगिता का भाव विशिष्ट स्पर्शवत्वं लक्षणमिति फलितार्थः इति जातम्। एतदुत्तरं प्रत्येकस्यापि लक्षणस्य दोषत्रयाः भवन्ति अतिव्याप्तिः अव्याप्तिः असम्भवः इति। तर्हि एतेषां दोषाणां निवृत्त्यर्थमेव प्रत्येकस्मिन्नपि लक्षणे विशेषणानि दीयन्ते। नाम इदानीं यत्किञ्चिद्वा विशेषणं दीयते चेत् तस्य किञ्चित् सार्थक्यं भवति लक्षणे। इदानीं रूपरहितत्वम् एवं स्पर्शवत्वम् इति अंशद्वयम् अस्ति वायुलक्षणे। तर्हि अंशद्वयस्यापि किञ्चित् सार्थक्यं भवेत्। नाम विशेषणानुपादाने विशेषणं नाम किं प्रकृते रूपरहितत्वं नाम रूपाभावः इति विशेषणम्। इदानीम् एतादृशविशेषणं न हि दीयते चेत् किं भवति पृथिव्यादित्रिके अतिव्याप्तिः। वायोः निरूपणार्थं यल्लक्षणमुक्तं तत् वायुवपेक्षया अन्यत्र भवति चेत् लक्ष्यापेक्षया अन्यत्रापि भवति चेत् तदानीम् अतिव्याप्तिर्नाम दोषो भवति। तथा च किं भवति इदानीं इदानीं विशेषणं न हि दीयते चेत् तर्हि लक्षणं कथं पर्यवस्यति स्पर्शवत्वम् इत्येव लक्षणं पर्यवस्यति। स्पर्शवत्वमित्येव लक्षणं स्यात् यदि वायोः तर्हि पृथिव्यां जले तेजसि
त्रिष्वपि स्पर्शः अस्ति इत्यतः स्पर्शवत्वम् इत्येतल्लक्षणं पृथिव्यादित्रिके अतिव्याप्तम्। अतः तद्वारणाय रूपरहितत्वम् इति दलं दीयते। तत्र त्रिषु रूपमेव अस्ति। पृथिव्यां तु सप्तविधं रूपमस्ति, जले तु अभास्वरशुक्लरूपमस्ति, तेजसि भास्वरशुक्लरूपमस्ति इत्यतः यत्किञ्चित् रूपवत्वमस्ति इत्यतः रूपरहितत्वं नाम रूपसामान्याभावः इत्यर्थः। अत एव रूपत्वावच्छिन्नप्रतियोगिताकः अभावः इत्युक्तं खलु। रूपत्वावच्छिन्नप्रतियोगिता इत्यनेन कः आशयः इत्युक्तौ यत् रूपसामान्याभावः, यत्किञ्चिदपि रूपं नास्ति इत्यर्थः। रूपत्वं कुत्र विद्यते? रूपत्वं कुत्र विद्यते? रूपे एव, रूपे धर्मः विद्यते रूपत्वं। रूपे नाम सर्वेषु रूपेषु विद्यते, सर्वेषु रूपेषु विद्यते। इदानीं मया अभावः रूपत्वावच्छिन्नप्रतियोगिताकः इत्युच्यते चेत् तर्हि यत्किञ्चिदपि रूपं नास्ति इत्यर्थः। इदानीं तत्रैव मया नीलरूपत्वावच्छिन्नप्रतियोगिताकः अभावः इत्युच्यते चेत् अर्थः कथं भवति? नीलरूपस्य सामान्याभावः नाम यदि रक्तरूपं यत्र अस्ति रक्तघटे तत्र नीलरूपत्वावच्छिन्नप्रतियोगिताकः अभावः अस्ति। अवगतम्? किन्तु रूपत्वावच्छिन्नप्रतियोगिताकः अभावः नास्ति रक्तघटे। किमर्थं? रक्तरूपेपि रूपत्वमस्ति। अतः रक्तरूपं यत्र अस्ति तत्र रूपत्वावच्छिन्नप्रतियोगिताकः अभावः नैव भवति। अतः अत्र पृथिव्यादित्रिके अतिव्याप्तिः तत्रापि स्पर्शवत्वसत्त्वात्। अतः सर्वदा इदं चिन्तनीयम् अस्माभिः। यदा विशेषणं नास्ति इत्यस्य आशयः कः इत्युक्तौ विशेष्यमात्रमस्ति इत्यर्थः। लक्षणे यत्किञ्चित् भवेत्, किमपि नास्ति इत्युक्तौ तत्र लक्षणमेव नास्ति इत्याशयः। अतः लक्षणे कश्चन भागः अस्ति, कश्चन भागः नास्ति इत्येवं चिन्तनीयम्। यदि रूपरहितत्वं नास्ति तर्हि स्पर्शवत्वमस्ति इत्याशयः। स्पर्शवत्वमात्रोक्तौ किं तत्र पृथिव्यादित्रिके अतिव्याप्तिः नाम पृथिव्याप्तेजस्सु अतिव्याप्तिः। अतः तद्वारणाय विशेषणोपादानं रूपरहितत्वमिति विशेषणं दीयते। तावन्मात्रोक्तौ तर्हि तत्र अतिव्याप्तिवारणार्थं यत् विशेषणं दत्तं तदेव भवतु लक्षणं। रूपरहितत्वम् इत्येव दलं भवतु। किमर्थं स्पर्शवत्वम् इति चेत् तावन्मात्रोपादाने आकाशादावतिव्याप्तिः इति। आकाशादिष्वतिव्याप्तिः। आकाश काल दिक् आत्मा मनस्सु इत्यर्थः आकाशादिः। आदिशब्देन अन्येषां सर्वेषामपि अन्येषां नाम एतेषां कालदिगात्ममनसां परिग्रहणं। तथा च आकाशकालदिगात्मसु अपि स्पर्शः रूपं नास्ति, तत्रापि रूपं नास्ति इत्यतः अतिव्याप्तिः। अत्र वायौ कुतः अतिव्याप्तिर्नोक्तः? आकाशादिपञ्चके इत्येव किमर्थमुक्तम्? वायोः एव लक्षणं भवति इदम्। अतः वायुः लक्ष्यं प्रकृते इति वक्तव्यम्। अतिव्याप्तिः कुत्र भवति? अलक्ष्ये यदि लक्षणं विद्यते चेत् तदानीम् अतिव्याप्तिः। अलक्ष्ये लक्ष्यभिन्ने। अतः वायोः लक्षणमस्ति इत्युक्तौ तदिष्टापत्तिः इष्यते। अतः एव खलु लक्षणं क्रियते। समाधानं। कदाचित् एवं फल्गुप्रश्नाः अपि भवन्ति मम। कदाचित् एवं रीत्या फल्गुप्रश्नाः भवन्त्येव। किमर्थम् इत्युक्तौ भवतां जागरूकता अस्ति वा न वा इति। इदानीं यत्र क्वापि इदानीं लागिन् कर्तव्यं चेत् एण्टर् कैप्चा इति भवति। किमपि तत्र कोड् दीयते अथवा ऐ एम् नाट् अ रोबोट् इति तत्र क्लिक् कर्तव्यं। तद्वत् इदानीं भवन्तः किं तत्र जागरूकाः वा सन्ति वा अथवा निद्रां कुर्वन्ति वा इति एकवारं तदा मध्ये मध्ये भवति। इदानीम् एतावता इदं जातम्। अतिव्याप्तिः। इदानीम् अतिव्याप्तिः इति नूतनतया श्रुतः पदार्थः अस्ति अतिव्याप्तिः इति। तर्हि अतिव्याप्तिर्नाम का इति ज्ञातव्यम्। पूर्वोक्तं त्रयः दोषाः भवन्ति लक्षणस्य। अतिव्याप्तिः, अव्याप्तिः, असम्भवः इति। अतिव्याप्तिर्नाम अलक्ष्ये लक्षणस्य सत्वम्।
अलक्ष्ये लक्षणस्य सत्वम् अलक्ष्ये नाम लक्ष्यभिन्ने इत्यर्थः न लक्ष्यम् अलक्ष्यम् इति नै तत्पुरुषः नै तत्पुरुषसमासः खलु तर्हि नै तत्पुरुषसमासे नयः कः अर्थः भवति चेत् भेदः अन्योन्याभावः अर्थः अत्यन्ताभावो वा अर्थः स्यात् अत्र प्रकृते भेदः अर्थः अलक्ष्ये इति गोः शृङ्गित्वं लक्षणमुक्तं चेत् अलक्ष्यभूत गोभिन्नमहिषादावति व्याप्तिः इदानीं गोः तस्य उदाहरणम् उच्यते गोः शृङ्गित्वम् इति लक्षणम् इति उक्तं गोः शृङ्गित्वं शृङ्गविशिष्टत्वम् इत्याशयः तर्हि शृङ्गित्वं लक्षणं चेत् गोभिन्ने गोषु सर्वत्र अस्ति इदमपि अत्र वक्तव्यम् अतिव्याप्तिस्थले लक्ष्ये लक्षणसत्त्वम् अपेक्षते लक्ष्यभिन्ने एव लक्षणसत्त्वमिति अलक्ष्ये लक्षणसत्त्वम् इत्युक्तम् अतः लक्ष्यभिन्ने लक्षणमस्ति इति कृत्वा अतिव्याप्तिः इति न वक्तव्यम् लक्ष्ये अपि लक्षणं विद्यते तथा च लक्ष्ये विद्यमानं सत् लक्षणं यदि अलक्ष्येपि विद्यते तर्हि अतिव्याप्तिर्नाम दोषः तथा च गवि अपि नाम अथवा गोषु सर्वत्रापि शृङ्गित्वमस्ति तद्भिन्नेष्वपि अस्ति व्याप्ति दोषेण दुष्टम् इति वक्तव्यम् इदमपि दोषः दुष्टः अनयोः कः भेदः दोषविशिष्टः दुष्टः भवति अतः अतिव्याप्तिः अव्याप्तिः असम्भवः इति एते दोषाः तर्हि लक्षणस्य एते भवन्ति तर्हि तादृशदोषदुष्टं दोषदूषितं लक्षणं किं भवति अतिव्याप्तं भवति अव्याप्तं भवति असंभवी भवति तथा च तेषां दोषः अतिव्याप्तिः अव्याप्तिः असंभवः इति एवं रीत्या वक्तव्यम् अत्र शब्दप्रयोग अवसरे किञ्चित् जागरूकतया भाव्यम् तत्रापि शृङ्गित्वस्य सत्त्वात् जातम् अव्याप्तिर्नाम लक्ष्यैकदेशावृत्तित्वम् लक्ष्यैकदेशः नाम एक क्वचित् इत्यर्थः लक्ष्ये क्वचित् इत्यर्थः यथा गोः नीलरूपवत्वं लक्षणमुक्तं चेत् गोः नीलरूपवत्वं नीलाः गावः सन्ति वा न वा इत्युक्तौ सन्ति अतः नीलरूपवत्वम् इदं लक्षणं क्वचित् नीलगोषु समन्वितं भवति तथापि सर्वाः अपि गावः नीलरूपविशिष्टाः इति वक्तुं नैव शक्यते अतः नीलगोभिन्नेषु नाम गोभिन्नेषु गोषु लक्ष्यभूतेषु लक्ष्यैकदेशे लक्षणमस्ति लक्ष्यैकदेशे लक्षणं नास्ति लक्ष्यैकदेशे नीलगोषु नीलरूपवत्वरूपलक्षणमस्ति लक्ष्यैकदेशे नीलगोभिन्नेषु श्वेतादिगोषु लक्षणं नीलरूपवत्वरूपलक्षणं नास्ति इत्यतः अव्याप्तमिदं लक्षणम् अथवा अस्य लक्षणस्य अव्याप्तिदोषः अव्याप्तमिदं लक्षणम् अथवा अस्य लक्षणस्य अव्याप्तिर्वा दोषः इत्येवं यथा गोः नीलरूपवत्वं लक्षणमुक्तं चेत् श्वेतगवि नीलरूपाभावाद् अव्याप्तिः जातम् तदुत्तरमस्ति असम्भवः असम्भवः असम्भवो नाम लक्ष्यमात्रे कुत्रापि लक्षणासत्त्वम् इदानीं पश्यतु किमर्थं मया अतिव्याप्तिस्थले लक्षणे लक्ष्ये लक्षणस्य सत्त्वम् अपेक्षितम् इत्युक्तम् यदि लक्ष्यभिन्ने एव लक्षणस्य सत्त्वम् अतिव्याप्तिर्नाम इति स्यात् तर्हि किं भवति असम्भवः नाम स एव खलु असम्भवः नाम किमस्ति लक्ष्यमात्रे लक्षणं नास्ति नाम तदितरस्मिन्नेव लक्षणमस्ति इत्याशयः तर्हि तदितरस्मिन्नेव लक्षणमस्ति इति अतिव्याप्तेः असम्भवस्य च कः भेदः इति चेत् अतिव्याप्तिः यत्र उच्यते तत्र लक्ष्येपि लक्षणसत्त्वमपेक्षते लक्ष्यभिन्नेपि लक्षणसत्त्वमपेक्षते असम्भवस्थले लक्ष्ये कुत्रापि लक्षणं नैव सम्भवति तदितरत्र एव सम्भवति इत्याशयः अवगतम् एवं भेदः अस्ति तर्हि किं तत्र गोः एकशपवत्वं यथा गोरेकशपवत्वं लक्षणमुक्तं चेत् शपः नाम ज्ञायते शपः खुरः इत्युच्यते खलु तत्र पादेषु विद्यते एवम् अश्वस्यापि समानं भवति किन्तु अश्वस्य एकः एव शपः भवति गोः तावत् शपद्वयं भवति अतः इदानीं यदि मया गोः एकशपवत्वम् इति इदं लक्षणम् उच्यते चेत् तर्हि इदं लक्षणं गवि कुत्रापि नैव सम्भवति
कुत्रापि नैव सम्भवति इति कृत्वा असम्भवः एव दोषः अन्यत्र एव अस्ति इत्यतः असम्भवरूपदोषवशात् तल्लक्षणम् असम्भवी तल्लक्षणम् असम्भवी इत्यतः एते त्रयः दोषाः एते सन्ति एते न स्युः कुत्र लक्षणे चिकीर्षितलक्षणे एते त्रयः दोषाः न स्युः तथा लक्षणं कर्तव्यम् इत्याशयः प्रत्येकमपि अतिव्याप्तेः अव्याप्तेः असम्भवस्यापि लक्षणमस्ति अग्रे अनन्तरम् इदानीम् अत्रैव स्थापयामः असम्भवः जातः अत्रैव भवतु अग्रे पश्यामः अनन्तरं श्वः पश्यामः